अस्यां जगदीदेव श्रीमान गोत्रोद्भवस्य गुणगल्लो गोत्रोद्भवस्य वेंकटरामरेड्डि नामदेयस्य भारती नाम्न्यः श्री जोषित नाम्न्यः श्री पूजित नाम्न्यः सह कुटुम्बानां विष्णु गोत्रोद्भवस्य संपत् नामदेयस्य अहल्या नाम्न्यः अर्शिनी नाम्न्यः ध्रुविका नाम्न्यः सह कुटुम्बानां क्षेमास्तैर धैर्य वीर्य विजया अभया आयुहारोग्यश्वर्य धनधान्य पुत्र बोधराभिवृद्ध्यर्थं धर्मार्थकं मोक्षागतिदर्भेदपुरुषार्थसिद्ध्यर्थं व्याधिवरदर्वक्षणाभीष्टराजबाधादिस्तरोपद्रवशान्त्यर्थमाध्यात्मिकादिदेविकादिभोजिका तावत्रिनिवारणार्थं मनोप्रसितकामनासिद्ध्यर्थं ये ग्रहाहरिष्टास्तानेषां देशं ग्राणमत्यन्तनुकूल्यतपरव्यत्तरमुत्तरोदराभिवृद्ध्यर्थं श्रीफणिलादवेद श्रीकल्याणविघ्नेश्वरस्वामिदेवताभिध्यार्थं मध्यपात्रघराचनं करिष्ये ॐ वेङ्कटेशाय नमः ॐ शेषाद्रिदयाय नमः ॐ ऋषिदुर्घोजराय नमः ॐ विष्णवे नमः संगीर्गणेशाय नमः ॐ वृषाद्रिवदे नमः ॐ एरमुत्रगणेशाय नमः ॐ सरस्वतीजुषे नमः ॐ कुमारगर्भवायुस्तदाय नमः ॐ तक्तवैकुण्ठलोकाय मन्दिरविहारिणे नमो रविन्द्रगोत्रेन्द्रस्वामिने नमः ॐ शङ्कराचार्यनेत्राब्जविजयाय नमः सोमदत्ताय नमः ॐ कृष्णाय नमः मुट्टिकिन्निवरभक्तये नमः ॐ वेङ्कटाय नमः सनकादि महायोगिपूजिताय नमः ఏడుగొండలవాడ వెంకటరమణ ఏడుగొండలవాడ వెంకటరమణ గోవింద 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 అది మందల అయిపోయిన పని గోవింద చెప్పండి గోవింద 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 పడుకోని ఇష్టం శ్రీలక్ష్మీదేవి ಹಡ್ಬೇಡ ಹಡ್ಬೇಡ ಏನಕ್ಕೆ ಹಡ್ಬೇಡ
ಎಡಬೇಡಿ ಏನ ಕಾಡಬೇಡಿ ನಡಲೇಂಡಿ ಅನ್ನಿ ಗೋವಿಂದ.